ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्त्रवस्त्रवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवते धीनामवित्रियवतु श्रीमहासरस्वत्यै नमः। गुरुब्रह्मा गुरुविष्णुं गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां हृदये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ देवीं वाचमजनयन्त देवास्ता विश्वरूपा पशवो वदन्ते सा नो मन्त्रेषु मूर्जं दुहाना धेनुर्वागस्मा अमुषष्टदैतो अयं मुहूर्तो सुमुहूर्त अस्तु। एतत्सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु। शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलः त्रयो संस्मरणार्धं सां सर्वतो जयमङ्गलो। शुक्लाम्बरधरो विष्णो शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। तथैव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं लक्ष्मीपते ते स्मरामि। यत्र योगीश्वर कृष्णो यत्र पार्थो दरुद्रः तत्र स्त्रीविजयोर्भूते ध्रुवाणि तिर्मतिर्मः स्मृते सकल।